कशी खबरच नाही महोदय वयं संस्कृतभाषां न जानीमः अतः अस्माकं पूर्वजः ज्ञानस्य यत् भण्डारं दत्तवन्तः तस्य उपयोगं कर्तुं वयम् असमर्थः। चिन्तयतु यदि संस्कृतभाषायाः ज्ञानं भवति तर्हि वयं किञ्चित् प्राप्तुं न शक्नुमः। पर पूछूं तो मैं जो संस्कृत सीखी जाओ तो मैं बंधु जावी मतलब न वयं संस्कृतं पठित्वा संशोधनं कर्तुं शक्नुमः। संस्कृतपठनस्य एकः लाभः उच्चारणशुद्धिः सुन्दर वाक्यवादः संस्कृतपठनेन जीवने अनुशासनम् आगच्छति सात्विकता प्रसरति तेन लाभः भविष्यति। तो समाज में लाभ नहीं हो रही सारी बात 100% साची महोदय वयं मार्केट वैल्यू विषये न चिन्तयामः तथापि एषा अस्माकं भाषा अस्ति। संस्कृतस्य अध्ययनं प्रत्येकस्य भाग्यस्य कर्तव्यम् अस्ति। संस्कृतं पठित्वा वयं कस्यापि उपरि उपकारं न करिष्यामः वयं केवलम् अस्माकं कर्तव्यस्य पालनं करिष्यामः। सारी बात સાંભળીને મને પણ સંસ્કૃત શીખવાની ઈચ્છા થઈ ગઈ અને તમે બોલતા સાંભળીને તો મને પણ થોડું આવડી ગયું। અહમ अपि मम कर्तव्यस्य पालनं कर्तुम् इच्छामि। तो आज જે વિષયો કીધા એ વિશે મારે જો થોડું વધારે જોવું જાણવું હોય તો મારે ક્યાં જવું? મહોદય ભવાન યોગ્ય સમયે ઉપસ્થિતઃ। सम्प्रति श्री सोमनाथ संस्कृत विश्वविद्यालय एवं संस्कृत साहित्य अकादमी गांधीनगर इत्यनयोः संयुक्तोपक्रमेण आंतरराष्ट्रीय संस्कृत परिषद प्रचलति। तत्र समग्रेभ्यः विश्वेभ्यः भारतस्य अनेकेभ्यः राज्येभ्यः संस्कृतस्य विद्वांसः आगत्य संस्कृते कीदृशं श्रेष्ठं साहित्यमस्ति तस्य उपयोगेन संस्कृतस्य विकासः कथं भवितुं अस्माकं शास्त्राणां रक्षणं कथं भवितुं शक्नोति इत्यस्मिन् विषये स्वकीयं संशोधनं प्रस्थापयन्तः सन्ति। आगच्छतु अहं भवन्तं प्रेरयामि स्वागतम्। जयतु अनेन प्रकारेण वयं ग्रामं नगरं गत्वा एतेन नाटकेन संस्कृतभाषायाः प्रचारं करिष्यामः। एतेन जनानां या मानसिकता अस्ति संस्कृतविषये यत् अज्ञानमस्ति तद् दूरीभविष्यति। अनेन प्रकारेण संस्कृतभाषायाः प्रचारः भविष्यति। एतत् समीचीनम् एतत् सर्वत्र कर्तव्यम् अस्ति। अत्र उपस्थिताः सर्वे मया सह भवन्तः सर्वे सम्मिलिताः सन्ति। भवन्तः अङ्गीकुर्वन्ति एतत् योग्यं तर्हि त्रिवारं हस्तमुपरि कृत्वा करणीयम् वदन्तु। अहं प्रश्नं पृच्छामि तदा भोः